मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। त्रैकाल्यं द्रव्यषट्कं नवपदसहितं जीवषट्कायनेशा पञ्चान्ये चास्तिकाया व्रतसमितिगतिज्ञानचारित्रभेदाः इत्येतन्मोक्षमूलम् त्रिभुवनमहितैः प्रोक्तमर्हद्भिरीशैः प्रत्येति श्रद्दधाति स्पृशति च मतिमान्यः स वै शुद्धदृष्टिः। सिद्धे चयपसिद्धे चौविहाराहणाफलं पत्ते वन्दिता अर्हन्ते वोच्छम् आराहणाकमसो उज्जोवणमोज्जवणम् निवहणं साहणं च निच्छरणं दंसननाणचरितं तवाणमाराहणाभणिया। सम्यक् दर्शन ज्ञान चारित्राणि मोक्षमार्गः। तत्त्वार्थ श्रद्धानन् सम्यक् दर्शनम् तन्निसर्गा दधिगमाद्वा जीवा जीवास्रव बंध संवर निर्जरा मोक्षास्तत्त्वं नामस्थापना द्रव्य भावतस्तन्यासः प्रमाण नयैरधिगमः निर्देशस्वामित्व साधनाधिकरण स्थिति विधानतः सत्संख्या क्षेत्र स्पर्शन कालांतर भावाल्प बहुत्वैश्च मतिश्रुतावधि मनः पर्यय केवलानि ज्ञानम् तत्प्रमाणे आद्ये परोक्षं प्रत्यक्ष मन्यत् मतिः स्मृतिः संज्ञा चिन्ताभिनिबोध इत्यनर्थान्तरं तदिन्द्रियानीन्द्रिय निमित्तम् अवग्रहे हावाय धारणाः बहु बहुविध क्षिप्रानिःसृतानुक्तध्रुवाणां सेत्राणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनेन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वयनेकद्वादशभेदं भवप्रत्योऽवधिर्देवनारकाणां क्षयोपशम निमित्तः षड्विकल्पः शेषाणां ऋजु विपुलमति मनः पर्ययः विशुद्ध्य प्रतिपाताभ्यां तद्विशेषः विशुद्धि क्षेत्र स्वामी विषयेभ्यो वधि मनः पर्ययोः मतिश्रुतयोर्निबन्धो द्रव्येष्व सर्वपर्यायेषु रूपेष्ववधेः तदनन्त भागे मनः पर्ययस्य सर्वद्रव्य पर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्नाचतुर्भ्यः मतिश्रुतावधियो विपर्ययश्च स दशतोरविशेषाद्यत्रच्छोपलब्धिरुन्मत्तवत् नैगं संग्रह व्यवहारार्जुसूत्र शब्द समभिरूढैवं भूता नयाः इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे प्रथमोऽध्यायः। नमो नमः। उपशमिकक्षायिको भावो मिश्रश्च जीवस्य स्वतत्त्वमौदयिक पारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्त्व चारित्रे ज्ञान दर्शन दान लाभ भोगोपभोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्धयश्चतुस्त्रि त्रि पञ्च भेदाः सम्यक्त्व चारित्र संयमा संयमाश्च गति कषाय लिंग मिथ्या दर्शना ज्ञाना संयता सिद्ध लेश्याश्चतुश्चतुस्त्रे कै कै कैक षट् भेदाः जीव भव्या भव्यत्वानि च उपयोगो लक्षणम् स द्विविधोष्ट चतुर्भेदः संसारिणो मुक्ताश्च समनस्का मनस्काः संसारिणस्त्रसस्थावराः पृथिव्यप्तेजो वायु वनस्पतयः स्थावराः द्वीन्द्रियादयस्त्रसाः पञ्चेन्द्रियाणि विविधानि निर्वृत्त्युपकरणे द्रव्येन्द्रियं। लब्ध्युपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षुः श्रोत्राणि स्पर्श रस गन्ध वर्ण शब्दास्तदर्थाः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमि पिपीलिका भ्रमर मनुष्यादीनामेकैक वृद्धानि संज्ञिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एक समया विग्रहा एकं द्वौ त्रीन् वा नाहारकः सम्मूर्छन गर्भोपपादा जन्म सचित्त शीत संवृताः सेतरा मिश्राश्चैकशस्तद्योनयः जरायु जाण्डजपोतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्छनम् औदारिक वैक्रियिकाहारक तैजस्कार्मणानि शरीराणि परं परं सूक्ष्मं प्रदेशतो संख्ये गुणं प्राक् तैजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदेकस्मिन्ना चतुर्भ्यः निरुपभोगमन्त्यं गर्भ सम्मूर्छनज माद्यम् औपपादिकं वैक्रियिकं लब्धि प्रत्ययञ्च तैजस्मपि शुभं विशुद्धमव्याघाति चाहारकं प्रमत्त संयतस्यैव नारक सम्मूर्छिनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिक चर्मोत्तम देहा संख्ये वर्षायुषो नपवर्त्यायुषः इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे द्वितीयोऽध्यायः। नमो नमः। रत्न शर्करा बालुका पंक धूम तमो महातमः प्रभा भूमयो घनाम्बो वाताकाश प्रतिष्ठाः सप्ताधोधः तासु 30 25 15 10 त्रिपञ्चोनैक नरकशत सहस्राणि 5 चैव यथाक्रमम् नारका नित्या शुभतरलेश्या परिणाम देह वेदना विक्रियाः परस्परो दीरित दुःखाः संक्लिष्टासुरो दीरित दुःखाश्च प्राक् चतुर्थ्याः तेष्वेकत्रिसप्तदश 17 22 33 सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीप लवणोदादयः शुभनामानो द्वीप समुद्राः द्विर्द्विर्विष्कम्भाः पूर्व पूर्व परिक्षेपिणो वलया कृतयः तन्मध्ये मेरुनाभिर्वृत्तो योजन शतसहस्र विष्कम्भो जम्बूद्वीपः भरत हैमवत हरिविदेह रम्यक हैरण्यवतैरावत वर्षाः क्षेत्राणि तद्विभाजिनः पूर्वापरायता हिमवन् महाहिमवन् निषध नील रुक्मी शिखरिणो वर्षधर पर्वताः हेमार्जुन तपनीय वैडूर्य रजत हेममयाः मणि विचित्र पार्श्वा उपरि मूले च तुल्य विस्ताराः पद्म महापद्म तिकिंच केसरी महापुंडरीक पुंडरीका ह्रदास्तेषामुपरि प्रथमो योजन सहस्रायामस्तदर्ध विष्कम्भो ह्रदः 10 योजनावगाहः तन्मध्ये योजनं पुष्करं तद्विगुण द्विगुणा ह्रदाः पुष्कराणि च तन्निवासिन्यो देव्यः श्री ह्री धृति कीर्ति बुद्धि लक्ष्म्यः पल्योपम स्थितयः ससामानिक परिषत्काः गंगा सिंधु रोहित द्रोहितास्य हरिद्धरी कांता सीता सीतोदा नारी नरकांता सुवर्ण रूप्य कूला रक्ता रक्तोदाः सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त्वपरगाः 14 नदी सहस्र परिवृता गंगा सिन्ध्वादयो नद्यः भरतः 26 5 योजन शत विस्तारः 6 चैकोनविंशति भागा योजनस्य तद्विगुण द्विगुण विस्तारा वर्षधर वर्षा विदेहान्ताः उत्तरा दक्षिण तुल्याः भरतैरावतयोर्वृद्धिह्रासौ षट्सम्याभ्यामुत्सर्पिण्यवसर्पिणीभ्याम् ताभ्यामपरा भूमयोऽवस्थिताः एकद्वित्रिपल्योपम स्थितयो हैमवतकहारी वर्षक दैव कुर्वकाः तथोत्तराः विदेहेषु संख्ये कालाः भरतस्य विष्कम्भो जम्बूद्वीपस्य 90 शतभागः द्विर्धातकी खण्डे पुष्करार्धे च प्राङ्मानुषोत्तरान् मनुष्याः आर्याम्लेच्छाश्च। भरतैरावत विदेहाः कर्मभूमियो यत्र देव कुरुत्तर कुरुभ्यः त्रिस्थिते परावरे त्रिपल्योपमान्तर मुहूर्ते तिर्यग्योनि जानाञ्च इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे तृतीयोऽध्यायः। नमो नमः। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेश्याः दशाष्ट पञ्च द्वादश विकल्पाः कल्पोपपन्न पर्यन्ताः इन्द्र सामानिकत्रायस्त्रिंश पारिषदात्मरक्षलोकपालानेक प्रकीर्णकाभियोग्य किल्बिषिकाश्चैकशः त्रायस्त्रिंश लोकपाल वर्ज्या ज्योतिष्काः पूर्वयोर्द्वीन्द्राः काय प्रविचारा आ ऐशानात् शेषाः स्पर्श रूप शब्द मनः प्रविचाराः परे प्रविचाराः भवनवासिनो सुरनाग विद्युत् सुपर्णाग्नि वातस्तनितो दधि द्वीप दिक्कुमाराः व्यन्तराः किन्नर किंपुरुष महोरग गंधर्व यक्ष राक्षस भूत पिशाचाः ज्योतिष्काः सूर्या चन्द्रमसौ ग्रह नक्षत्र प्रकीर्णक तारकाश्च मेरु प्रदक्षिणा नित्य गतियो नृलोके तत्कृतः काल विभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि सौधर्मैशान सानत कुमार माहेन्द्र ब्रह्म ब्रह्मोत्तर लांतव कापिष्ट शुक्र महाशुक्र शतार सहस्रारे श्वानत प्राणतियो रारणाचितियोर्नवसु ग्रैवेयकेषु विजय वैजयंत जयंता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुखद्युतिलेश्या विशुद्धीन्द्रियावधि विषयतोऽधिकाः गति शरीर परिग्रहाभिमानतो हीनाः पीत पद्म शुक्ललेश्यादित्रिशेषेषु प्राग्रैवेयकेभ्यः कल्पाः ब्रह्मलोकालया लौकान्तिकाः सारस्वतादित्य वहन्यरुण गर्दतोय तुषिता व्याबाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिक मनुष्येभ्यः शेषास्तिर्यग् योनयः स्थितिरसुरनाग सुपर्ण द्वीप शेषाणां सागरोपम त्रिपल्योपमार्धहीनमिताः सौधर्मैशानयोः सागरोपमेधिके सानत कुमार माहेन्द्रयोः सप्त त्रिसप्त नवैकादश त्रयोदश पञ्चदशभिरधिकानि तु आर्णाच्युतादूर्ध्वमैकैकेन नवसु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपमधिकम् परतः परतः पूर्वा पूर्वानन्तरा नारकाणाञ्च द्वितीयादिषु 10 वर्ष सहस्राणि प्रथमायां भवनेषु च व्यन्तराणाञ्च परापल्योपमधिकम् ज्योतिष्काणाञ्च तदष्टभागोपरा लौकान्तिकानामष्टौ सागरोपमाणि सर्वेषाम् इति तत्त्वार्थसूत्रे मोक्षशास्त्रे चतुर्थोऽध्यायः। नमो नमः। अजीव काया धर्मा धर्माकाश पुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्यरूपाणि रूपिणः पुद्गलाः आ आकाशादेकद्रव्याणि निष्क्रियाणि च असंख्येयाः प्रदेशा धर्मा धर्मैक जीवानाम् आकाशस्यानन्ताः संख्यया संख्येयाश्च पुद्गलानां नाणोः लोकाकाशे वगाहः धर्मा धर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असंख्ये भागादिषु जीवानां प्रदेश संहार विसर्पाभ्यां प्रदीपवत् गतिस्थित्युपग्रहो धर्माधर्मयोरुपकारः आकाशस्यावगाहः शरीर वाङ्मनः प्राणापानाः पुद्गलानां सुख दुःख जीवित मरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तना परिणामक्रियाः परत्वापरत्वे च कालस्य स्पर्श रस गंध वर्णवन्तः पुद्गलाः शब्द बंध सूक्ष्म स्थौल्य संस्थान भेद तमश्छाया तपोद्योतवन्तश्च अणवः स्कन्धाश्च भेद संघातेभ्य उत्पद्यन्ते भेदादणुः भेद संघाताभ्यां सद्रव्य लक्षणम् उत्पाद व्यय द्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पित सिद्धेः स्निग्ध रुक्षत्वात् बन्धः न जघन्य गुणानां गुणसाम्ये सदृशानां द्व्यधिकादि गुणानान्तु बन्धेऽधिकौ पारिणामिकौ च। गुणपर्यवत् द्रव्यम् कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे मोक्षशास्त्रे पञ्चमोऽध्यायः। नमो नमः। काय वाङ् मनः कर्मयोगः स आस्रवः शुभः पुण्यस्याशुभः पापस्य स कषायाकषाययोः साम्परायिकेर्यापथयोः इन्द्रिय कषायव्रतक्रियाः 5 4 5 25 संख्याः पूर्वस्य भेदाः। तीव्र मंद ज्ञाताज्ञात भावाधिकरण वीर्य विशेषेभ्यस्तद्विशेषः अधिकरणं जीवा जीवाः आद्यन् समरं समारंभारंभ योग कृतकारितानुमत कषाय विशेषैस्त्रिस्त्रिस्त्रिश्चतुश्चैकशः निर्वर्तना निक्षेप संयोग निसर्गा द्विचतुर्द्वित्रिभेदाः परम् तत्प्रदोष निह्नव मात्सर्यान्तराया साधनोपघाता ज्ञान दर्शनावरणयोः दुःख शोक तापाक्रन्दन वध परिदेव नान्यात्मपरो भयस्थान्य सद्वेद्यस्य भूत प्रत्यनुकम्पादान सराग संयमादि योगः क्षान्तिः शौचमिति सद्वेद्यस्य केवलिश्रुत संघ धर्म देवावरणवादो दर्शन मोहस्य कषायोदयात् तीव्र परिणामश्चारित्र मोहस्य बह्वारंभ परिग्रहत्वन्नारकस्यायुषः माया तैर्यग्योनस्य अल्पारंभ परिग्रहत्वं मानुषस्य स्वभाव मार्दवञ्च निःशील व्रतत्वञ्च सर्वेषां सराग संयम संयमा संयमा काम निर्जरा बाल तपांसि दैवस्य सम्यक्त्वञ्च योग वक्रता विसंवादनञ्चाशुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शील व्रतेष्वनतिचारो भीक्ष्ण ज्ञानोपयोग संवेगो शक्ति तस्त्याग तपसी साधु समाधिर वैयावृत्त्यकरणमर्हदाचार्य बहुश्रुत प्रवचन भक्तिरावश्यका परिहानिर्मार्ग प्रभावना प्रवचन वत्सलत्वमिति तीर्थकरत्वस्य परात्मनिंदा प्रशंसे सदसद्गुणोच्छादनोद्भावने च नीचैर्गोत्रस्य तद्विपर्ययो नीचैर्वृत्त्यनुत्सेकौ चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थसूत्रे मोक्षशास्त्रे षष्ठोऽध्यायः। नमो नमः। हिंसा नृतस्तेया ब्रह्म परिग्रहेभ्यो विरतिर्व्रतम् देश सर्वतोऽणुमहति तत्स्थैर्यार्थं भावनाः 5 5 वाङ्मनोगुप्तिर्यादान निक्षेपण समित्यालोकित पान भोजनानि 5 क्रोध लोभ भीरुत्व हास्य प्रत्याख्यानान्यनुवीचि भाषणं च 5 शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादाः 5 स्त्री राग कथा श्रवण तन्मनोहरांग निरीक्षण पूर्वरतानुस्मरण व्रश्रेष्ठ रस स्वशरीर संस्कार त्यागाः 5 मनोज्ञा मनोज्ञेन्द्रिय विषय राग द्वेष वर्जनानि 5 हिंसादिष्विहामुत्रापायावद्य दर्शनम दुःखमेव वा मैत्री प्रमोद कारुण्य माध्यस्थ्यानि च सत्त्वगुणाधिक क्लिश्यमाना विनयेषु जगत्काय स्वभावौ वा संवेग वैराग्यार्थं प्रमत्त योगात् प्राण व्यप्रोपणं हिंसा असदभिधान मन्द्रितम् अदत्ता दानंस्तेयम् मैथुन ब्रह्म मूर्छा परिग्रहः निशल्यो व्रति अगार्यनगारश्च अणुव्रतो गारी दिग्देशानर्थ दंड विरति सामायिक प्रोषधोपवासोपभोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नश्च मारणान्तिकीं सल्लेखनान् जोषिता शंका कांक्षा विचिकित्सान्य दृष्टि प्रशंसा संस्तवाः सम्यक् दृष्टिरतिचाराः व्रतशीलेषु 5 5 यथाक्रमं बन्ध वदच्छेदाति भारारोपणान्न पान निरोधाः मिथ्योपदेशरहुभ्याख्यान कूटलेखक क्रियान्यासापहार साकार मंत्रभेदाः स्तेन प्रयोक्तदार्हतादान विरुद्ध राज्यातिक्रम हीनाधिक मानोन्मान प्रतिरूपक व्यवहाराः पर विवाह करणे त्वरिका परिग्रहिता परिग्रहिता गमनानंग क्रीडा काम तीव्राभिनिवेशाः क्षेत्र वास्तु हिरण्य सुवर्ण धन धान्य दासी दास कुप्य भाण्ड प्रमाणातिक्रमाः। ऊर्ध्वाधस्तिर्यग् व्यतिक्रम क्षेत्र वृद्धि स्मृत्यन्तराधानानि आनयन प्रेष्य प्रयोग शब्द रूपानुपात पुद्गलक्षेपाः कन्दर्प कौतकुच्च मोखर्यासमीक्षाधिकरणोपभोग परिभोगानर्थज्ञानि योग दुः प्रणिधानानादर स्मृत्यनुपस्थानानि अप्रत्यवेक्षिता प्रमार्जितोत्सर्गादान संस्तरोपक्रमणानादर स्मृत्यनुपस्थानानि सचित्त संबंध सम्मिश्राभिषव दुः पक्वाहाराः सचित्त निक्षेपाभिधान परव्यपदेश मात्सर्य कालातिक्रमाः जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहार्थं स्वस्यातिसर्गो दानं विधिद्रव्यदात्री पात्र विशेषात् तद्विशेषः इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे सप्तमोऽध्यायः। नमो नमः। मिथ्या दर्शनाविरति प्रमाद कषाय योगा बंध हेतवः स कषायत्वात् जीवः कर्मणो योग्यान् पुद्गलानादत्ते सबन्धः प्रकृतिस्थित्यनुभव प्रदेशास्तद्विधयः आद्योज्ञान दर्शनावरण वेदनीय मोहनीयायुर्नाम गोत्रान्तरायाः 95 24 द्विपञ्चभेदा यथाक्रमम् मतिश्रुतावधि मनः पर्यय केवलानां चक्षुरचक्षुरवधि केवलानां निद्रा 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 प्रचला प्रचला प्रचलास्त्यान् ग्रन्थयश्च स दशद्वेद्ये दर्शन चारित्र मोहनीया कषाय कषाय वेदनीयाख्यास्त्री 2 9 16 भेदाः सम्यक्त्व मिथ्यात्व तदुभयान्य कषाय कषायौ हास्य रत्य रति शोक भय जुगुप्सास्त्री पुन्न पुंसक वेदा अनंतानुबंध प्रत्याख्यान प्रत्याख्यान संज्वलन विकल्पाश्चैकशः क्रोध मान माया लोभाः नारद तैर्यज्ञोन मानुष दैवानि गति जाति शरीरांगोपांग निर्माण बंधन संघात संस्थान संघनन स्पर्श रसगंध वर्णानुपूर्व्या गुरु लघुपघात परघाता तपोद्योतोच्छ्वास विहायोगतयः प्रत्येक शरीरत्रस सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्थिरादेयशः कीर्ति सेतराणि तीर्थकरत्वञ्च उच्चैर्नीचैश्च दान लाभ भोगोपभोग वीर्याणाम् आदितस्तिसृणा मन्त्रायस्य च 30 सागरोपम कोटि कोट्यः परास्थितिः 70 यस्य 20 गोत्रयोः 33 सागरोपमान्यायुषः अपरा 12 मुहूर्ता वेदनीयस्य नाम गोत्रयोरष्टौ शेषाणामन्तर्मुहूर्ता विपाकोऽनुभवः स यथानां ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योग विशेषात् सूक्ष्मैक क्षेत्रावगाह स्थिताः सर्वात्म प्रदेशेष्वनन्तानन्त प्रदेशाः सद्वेद्य शुभायुर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे अष्टमोऽध्यायः। नमो नमः। आस्रव निरोधः संवरः स गुप्ति समिति धर्मानुप्रेक्षा परिषह जय चारित्रैः तपसा निर्जराच सम्यग् योग निग्रहो गुप्तिः ईर्या भाषैषणादा निक्षेपोत्सर्गाः समितयः उत्तम क्षमा मार्दवार्जव शौच सत्य संयम तपस्त्यागा किंचन्य ब्रह्मचर्याणि धर्मः अनित्या शरण संसार एकत्वान्यत्वा शुच्यास्रव संवर निर्जरा लोकबोधि दुर्लभ धर्म स्वाख्या तत्त्वानुचिन्तन मनुप्रेक्षाः मार्गाच्यवन निर्जरार्थं परिषोढव्याः परिषहाः क्षुत्पिपासा शीतोष्णदंशमशक नाग्न्या रतिस्त्रीचर्या निषद्या शय्या क्रोशवध याचना लाभ रोग तृणस्पर्शमल सत्कार पुरस्कार प्रज्ञा ज्ञाना दर्शनानि सूक्ष्म सांप्राय छद्मस्थ वीतरागयोश्चतुर्दश 11 जिने पादर सांप्राये सर्वे ज्ञानावर्णे प्रज्ञा ज्ञाने दर्शन मोहान्तराययोरदर्शना लाभौ चारित्र मोहे नाज्ञा रतिस्त्री निषद्या क्रोश याचना सत्कार पुरस्काराः वेदनीये शेषाः एकादयो भाज्या युगपदे कस्मिन्नैकोन विंशतेः सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्राय यथाख्यातमिति चारित्रम् अंशनाव मौदर्य वृत्ति परिसंख्यान रस परित्याग विविक्त शय्यासन काय क्लेशा बाह्यं तपः। प्रायश्चित्त विनय वैयावृत्य स्वाध्याय व्युत्सर्ग ध्यानान्युत्तरम् 9 14 पंचद्विभेदा यथाक्रमं प्राक् ध्यानात् आलोचन प्रतिक्रमण तदुभय विवेक व्युत्सर्ग तपश्चेत परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्षज्ञान गण कुल संघ साधु मनोज्ञानां वाचना प्रच्छनानुप्रेक्षाम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपध्योः उत्तम संगणनस्यैकाग्रचिन्ता निरोधो ध्यानमान्तर्मुहूर्तात् आर्त रौद्र धर्म्य शुक्लानि परे मोक्ष हेतु आर्तमनोज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृति समन्वाहारः विपरीतं मनोज्ञस्य वेदनायाश्च निदानञ्च तदविरत देशविरत प्रमत्त संयतानां हिंसा नृतस्तेय विषय संरक्षणेभ्यो रौद्रमविरत देशविरतयोः आज्ञापाय विपाक संस्थान विचयाय धर्म्यं शुक्ले चाद्ये पूर्वविदः परे केवलिनः पृथक्त्वैकत्व वितर्क सूक्ष्म क्रिया प्रतिपादि विपरत क्रिया निवर्तीने त्रेक योगकाय योगा योगानाम् एकाश्रय सवितर्क विचारे पूर्वे अविचारं द्वितीयं वितर्कः श्रुतं विचारोर्थ व्यंजन योग संक्रांतिः सम्यक दृष्टि श्रावक वीरतानंत वियोजक दर्शन मोह क्षपकोपशमकोप शांत मोह क्षपक क्षीण मोह जिनाः क्रमशो संख्ये गुण निर्जराः पुलाक बकुश कुशील निर्ग्रंथ स्नातका निर्ग्रंथाः संयमश्रुत प्रतिसेवना तीर्थ लिंग लेशोपपाद स्थान विकल्पतः साध्याः इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे नवमोऽध्यायः। नमो नमः। मोहक्षयाज्ञान दर्शनावर्णांतराय क्षयाच्च केवलम् बंध हेतु भाव निर्जराभ्यां कृष्ण कर्म विप्रमोक्षो मोक्षः औपशमिकादि भव्यत्वानाञ्च अन्यत्र केवल सम्यक्त्व ज्ञान दर्शन सिद्धत्वेभ्यः तदनंतर मूर्ध्वं गच्छत्यालोकान्तात् पूर्व प्रयोगादसंगत्वात् बन्धच्छेदात् तथा गति परिणामाच्च आविद्ध कुलाल चक्रवत् व्यपगत लेपालाम्बु वदेरण्ड बीज वदग्नि शिखावच्च धर्मास्तिकाया भावात् क्षेत्र काल गति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनांतर संख्याल्प बहुत्वतः साध्याः इति तत्त्वार्थ सूत्रे मोक्षशास्त्रे दशमोऽध्यायः। नमो नमः। अक्षर मात्र पदस्वरहीनं व्यंजन संधि विवर्जित रेफं साधुभिरत्र मम क्षमितव्यं को न विमुह्यति शास्त्र समुद्रे दशाध्याये परिच्छिन्ने तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवैः तत्त्वार्थसूत्रकर्तारौ गृद्धपिच्छोपलक्षितम् वन्दे गणीन्द्रसञ्जात उमास्वामी मुनीश्वरम् उमास्वामी मुनीश्वरम् उमास्वामी मुनीश्वरम्।